जय गुरुजी। अथ श्री शिव महापुराणे चतुर्थ्या कोटिरुद्र संहिता अथ पंचमोऽध्यायः। सूत उवाच। कालज्जरे गिरो दिव्ये नीलकण्ठो महेश्वर लिङ्गरूप सदा चैव भक्तानन्दप्रद सदा महिमा तस्य दिव्योऽस्ति श्रुतिस्मृतिप्रकीर्तितः तीर्थं तदाख्याया तत्र स्नानात् पातकनाश्कृत रेवातीरे यानि सन्ति शिवलिङ्गानि सुव्रता सर्वसौख्यकराणीह तेषां संख्या न विद्यते सा च रुद्रस्वरूपा हि दर्शनात् पापहारिका तस्यां स्थिताश्च ये केचित् पाषाणा शिवरूपिण तथापि च प्रवक्ष्यामि यथान्यानि मुनीश्वरा प्रधानशिवलिङ्गानि भुक्तिमुक्तिप्रदानि च आर्तेश्वरसुनामा हि वर्तते पापहारक परमेश्वर इति ख्यातः सिंहेश्वर इति स्मृतः शर्मेशश्च तथा चात्र कुमारेश्वर एव च पुण्डरीकेश्वरः ख्यातो मण्डपेश्वर एव च तीक्ष्णेश नाम तत्रासीत् दर्शनात् पापहारक धुन्धुरेश्वर नामासीत् पापहा नर्मदतटे शूलेश्वर इति ख्यातस्तथा कुम्भेश्वर स्मृत कुबेरेश्वर नामापि तथा सोमेश्वर स्मृत नीलकण्ठो मङ्गलेशो मङ्गलायतनो महान् महापीश्वरो देव स्थापितो हि हनुमता ततश्च नन्दिको देवो हत्याकोटिनिवारक सर्वकामार्थदश्चैव मोक्षदो हि प्रकीर्तिता नन्दिकेशं च यश्वेश्व पूजयेत् परया मुदा नित्यं तस्याखिला सिद्धिं भविष्यति न संशय तत्र तीरे च स्नाति रेवायां मुनिसत्तमा तस्य कामाश्च सिद्ध्यन्ति सर्वं पाप विनश्यति ऋषयोचु एवं तस्य च महात्म्यं कथं तत्र महामते नन्दिकेशस्य कृपाय तथ्यतां च त्वया तुना सूत उवाच सम्यक् पृष्ठं भवद्भिश्च कथयामि यथा श्रुतं शौनकाद्याश्च मुनयः सर्वे हि शृणुतादरात् पुरा युधिष्ठिरेणैवं पृष्ठश्च ऋषिसत्तमः यथोवाच तथाहं वच्मि भवत्स्नेहानुसारतः रेवायाः पश्चिमे तीरे कर्णिकी नाम वैपुरी विराजते सुशोभाढ्या चतुर्वर्णसमाकुला तत्र द्विजवरः कश्चित् दूतस्य कुलसम्भव काश्यां गतश्च पुत्राभ्यां पयित्वा स्वपत्नीकां तत्रैव समृतो विप्रः पुत्राभ्यां च श्रुतं तदा तदीयं चैव तत्कृत्यं चक्राते पुत्रकावुभौ पत्नी च पालयामास पुत्रो पुत्रहितेशिणी किञ्चिच्च च वर्जयित्वा च विभक्तं वैधनं तथा स्वीयं च रक्षितं किञ्चित् वनं मरणहेतवे ततश्च द्विजपत्नीः कियत्काले गते च सा कदाचित् क्रियमाणा सा विविधं पुण्यमाचरात् न मृता देवयोगेन द्विजपत्नी च सा द्विजा
यदा प्राणान्न मुमुच्ये माता दैवात् तयोश्च सा तददृष्ट्वा जननीकण्ठ पुत्रकावूचतुस्तदा पुत्रावूच किं न्यूनं विद्यते मात कष्टं यद्विद्यते महत् व्रीयतां तद्रुतं प्रीत्या तदा वां करवावहे। सूत उवाच तच्छ्रुत्वोक्तं तया तत्र न्यूनं मे विद्यते बहु तदेव क्रियते चेद्वै सुखेन मरणं भवेत्। ज्येष्ठपुत्रश्च यस्तस्यास्तेनोक्तं कथ्यतां त्वया करिष्यामि तदेतद्वि तया च कथितं तदा। द्विजपत्न्युवाच शृणु पुत्रवच प्रीत्या पुरासीन्मे मनस्पृहा काश्यां गन्तुं तथा नासीदिदानीं म्रियते पुनः। ममास्थीनि त्वया पुत्र क्षेपणीयान्यतन्द्रितं गङ्गाजले शुभं तेद्य भविष्यति न संशय। सूत उवाच इत्युक्ते च तया मात्रा स ज्येष्ठतनयो ब्रवीत् मातरं मातृभक्तस्तु सुव्रतां मरणोन्मुखीं। पुत्र उवाच मातस्त्वया सुखेनैव प्राणास्त्याज्या न संशय तव कार्यं पुरा कृत्वा पञ्चात्कार्यं मदीयकम् इति हस्ते जलं दत्त्वा यावत् पुत्रो गृहं गत तावत् सा च मृता तत्र हरस्मरणतत्परा। तस्या चैव तु यत्कृत्यं तत्सर्वं संविधाय स मासिकं कर्म कृत्वा तु गमनाय प्रचक्रमे। द्वयो श्रेष्ठतरो यो वै सुवादो नाम विश्रुत तदस्थिति समादाय निःसृतस्तीर्थकाम्यया सङ्गगृह सेवकं कच्चिते तेनैव सहितस्तदा। आश्वास्य भार्यां पुत्राश्च मातुप्रियचिकीर्षया श्राद्धदानादिकं भोज्यं कृत्वा विधिमनुत्तमं मङ्गलस्मरणं कृत्वा निर्जगाम गृहादद्विज। तदीने योजनं गत्वा 20 ग्रामके शुभे उवासास्तं गते भानो गृहे विप्रस्य कस्यचित् चक्रे सन्ध्यादिसत्कर्म सद्विजो विधिपूर्वकं स्तवादिकृतवास्तत्रं शम्भोरद्रुतकर्मणः सेवकेन तदा युक्तो ब्राह्मणः संस्थितस्तदा। यामिनी च गता तत्र मुहूर्तद्वयसंमिता एतस्मिन्नन्तरे तत्रैक अमाश्चर्यमभूत्तदा। शृणुतादरस्ततश्च मुनयो वो वदाम्यहम्। इति श्रीशिवमहापुराणे चतुर्थ्या कोटिरुद्रसंहिता नन्दिकेश्वरमाहात्म्ये ब्राह्मणीमरणवर्णनं नाम 5मोऽध्यायः। जय गुरुजी।